ओम श्री गणेशाय नमः। अथ श्री विष्णु कवच स्तोत्रम्। अथ ध्यानम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः
जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्योऽवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्योऽवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं
वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी
अंगे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत् मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत् मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं
नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु, पश्चात् श्रीः सदक्षिणे, श्रीकृष्ण उत्तरे पातु, श्रीगोविष्णुश्च सर्वशः। ऊर्ध्वं मे नन्दिनी पातु, अधस्तात् क्षारङ्भृत् सदा। पादौ पातु सरोजाङ्गी, अङ्गे पातु जनार्दनः। जानुनी मे जगन्नाथः, ऊरू पातु त्रिविक्रमः। गुह्यं पातु हृषीकेशः, पृष्ठं पातु ममाव्ययः। पातु नाभिं ममानन्तः, कुक्षिं राक्षसमर्दनः। दामोदरो मे हृदयं, वक्ष्यः पातु नृकेसरी। करौ मे कालियारातिः, भुजौ भक्तार्तिभञ्जनः। कण्ठं कालाम्बुदश्यामः, स्कन्धौ मे कंसमर्दनः। नारायणो मे व्यान्नासां, कर्णौ मे च प्रभञ्जनः। कपालं पातु वैकुण्ठः, जिह्वां पातु दयानिधिः। आस्यं दशास्य हन्ताव्यात्, नेत्रे मे पद्मलोचनः। भ्रुवौ मे पातु भूमा च, ललाटं मे सदाच्युतः। मुखं मे पातु गोविन्दः, शिखां गरुडवाहनः। मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः। पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः। सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं, सर्वरोगप्रशमनं, सर्वशत्रुविनाशनम्। एवं जजाप तत्काले, स्यात्परश्चाक्षरं परं। त्रिसन्ध्यं यः पठेच्छुद्धः, सर्वत्र विजयी भवेत्। मेघश्यामं पीतकौशेयवासं, श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं। पुण्योपेतं पुण्डरीकायताक्षं, विष्णुं वन्दे सर्वलोकैकनाथं। सशङ्खचक्रं सकिरीटकुण्डलं, सपीतवस्त्रं सरसीरुहेक्षणं। सहारवक्षस्थलशोभिकौस्तुभं, नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु, पश्चात् श्रीः सदक्षिणे, श्रीकृष्ण उत्तरे पातु, श्रीगोविष्णुश्च सर्वशः। ऊर्ध्वं मे नन्दिनी पातु, अधस्तात् क्षारङ्भृत् सदा। पादौ पातु सरोजाङ्गी, अङ्गे पातु जनार्दनः। जानुनी मे जगन्नाथः, ऊरू पातु त्रिविक्रमः। गुह्यं पातु हृषीकेशः, पृष्ठं पातु ममाव्ययः। पातु नाभिं ममानन्तः, कुक्षिं राक्षसमर्दनः। दामोदरो मे हृदयं, वक्ष्यः पातु नृकेसरी। करौ मे कालियारातिः, भुजौ भक्तार्तिभञ्जनः। कण्ठं कालाम्बुदश्यामः, स्कन्धौ मे कंसमर्दनः। नारायणो मे व्यान्नासां, कर्णौ मे च प्रभञ्जनः। कपालं पातु वैकुण्ठः, जिह्वां पातु दयानिधिः। आस्यं दशास्य हन्ताव्यात्, नेत्रे मे पद्मलोचनः। भ्रुवौ मे पातु भूमा च, ललाटं मे सदाच्युतः। मुखं मे पातु गोविन्दः, शिखां गरुडवाहनः। मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः। पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः। सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं, सर्वरोगप्रशमनं, सर्वशत्रुविनाशनम्। एवं जजाप तत्काले, स्यात्परश्चाक्षरं परं। त्रिसन्ध्यं यः पठेच्छुद्धः, सर्वत्र विजयी भवेत्। मेघश्यामं पीतकौशेयवासं,
श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत् मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं
सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः। ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा। पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः। जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः। गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः। पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः। दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं। करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः। कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः। नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः। कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः। आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः। भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः। मुखं मे पातु गोविन्दः शिखां गरुडवाहनः। मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः। पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः। सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः। ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा। पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः। जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः। गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः। पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः। दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं। करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः। कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः। नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः। कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः। आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः। भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः। मुखं मे पातु गोविन्दः
शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्योऽवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्योऽवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां
कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः
कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गे अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरीं करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्।